शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। मुनिरुवाच कथं नाम्नां सहस्रं तं गणेश उपदिष्टवान् शिवदं तन्ममाचक्ष्व लोकानुग्रहतत्परा। ब्रह्मोवाच देवः पूर्वं पुरारातिः पुरत्रयो जयोद्यमे अनर्चनात् गणेशस्य जातो विघ्नकुलः किल। मनसा स विनिर्द्राय ददृशे विघ्नकारणं महागणपतिं भक्त्या समभ्यर्च्य यथाविधि। विघ्नप्रशमनोपायमपृच्छद परिश्रमम् सन्तुष्टः पूजया शम्भोर्महागणपतिः स्वयं। सर्वविघ्नप्रशमनं सर्वकामफलप्रदम् ततस्तस्मै स्वयं नाम्नां सहस्रमिदमब्रवीत्। अस्य श्रीमहागणपतिसहस्रनामस्तोत्रमालमन्त्रस्य गणेश ऋषिः महागणपतिर्देवता नानाविधानि छन्दांसि उमिति बीजं तुङ्गमिति शक्तिः स्वाहा शक्तिरिति कीलकम् सकलविघ्नविनाशनद्वार श्रीमहागणपति प्रसादसिद्ध्यर्थे जपे विनियोगः। श्रीगणपतिरुवाच ॐ गणेश्वरो गणक्रीडो गणनाथो गणाधिपः एकदन्तो वक्रतुण्डो गजवक्त्रो महोदरः लम्बोदरो धूम्रवर्णो विकटो विघ्ननाशनः सुमुखो दुर्मुखो बुद्धो विघ्नराजो गजाननः भीमः प्रमोदः मोदः सुरानन्दो मदोत्कटः हेरम्बः शम्बरः शम्भुर्लम्बकर्णो महाबलः नन्दनो लम्पटो भीमो मेघनादो गणञ्जयः विनायको विरूपाक्षो वीरः शूरवरप्रदः महागणपतिर्बुद्धिप्रियः क्षिप्रप्रसादनः रुद्रप्रियो गणाध्यक्ष उमापुत्रो गणाशनः कुमारगुरुरीशानपुत्रो मूषकवाहनः सिद्धिप्रियः सिद्धिपतिः सिद्धः सिद्धिविनायकः अविघ्नस्तुम्बुरुः सिंहवाहनो मोहिनीप्रियः कटं राजपुत्रः शाकालः संमितोमितः कूष्माण्डसामसम्भूतिर्दुर्जयो धूर्जयो जयः भूपतिर्भुवनपतिर्भूतानां पतिरव्ययः विश्वकर्ता विश्वमुखो विश्वरूपो निधिर्गुणः कविः कवीनां वृषभो ब्रह्मण्यो ब्रह्मवित्प्रियः ज्येष्ठराजो निधिपतिर्निधिप्रियपतिप्रियः हिरण्मयपुरान्तहस्तः सूर्यमण्डलमध्यगः कराहतीध्वस्तसिन्धुसलिलः पूषदन्तभितुः उमाङ्गकेलिकुतुकी मुक्तिदः कुलपावनः किरीटिकुण्डलीहारी वनमाली मनोमयः वैमुख्य अथ दैत्यश्रीपाद अतिजितक्षितिः सद्यो जातः स्वर्णमुञ्जमेखली दुर्निमित्तहृतुः दुःस्वप्नहृत्प्रसहनो गुणिनादप्रतिष्ठितः सुरूपः सर्वनेत्राद्रिवासो वीरसनाश्रयः पीताम्बरः कण्डरधः कण्डवैशाखसंस्थितः चित्रांगः श्यामदशनो बालचन्द्रो अविर्भुजः योगादिपस्तारकस्तः पुरुषो गजकर्णकः गणाधिराजो विजयः स्थिरो गजपतिध्वजी देवदेवः स्मरः प्राणदीपको वायुकीलकः विपश्चिद्वरदो नादो नादभिन्नमहाचलः वराहरदनो मृत्युञ्जयो व्याघ्रजिनाम्बरः
इच्छाशक्तिद्बहो देवत्रात दैत्यविमर्दनः शम्भुवक्त्रोद्भवः शम्भुकोपः शम्भु आस्यभुः शम्भुतेजः शिवशोकः हरिगौरीसुकावहः उमाङ्गमलजो गौरीतेजो भुस्वर्धुनीभवः यज्ञकायो महानादो गिरिवर्ष्मशुभाननः सर्वात्म सर्वदेवात्म ब्रह्ममूर्धककुत्प्रसृति ब्रह्माण्डकुम्भश्चिद्व्योमबालः सत्यशिरोरुहः जगज्जन्मलयोन्मेषनिमेषोऽग्न्यर्कसोमदृक् गिरीन्द्रकरदो धर्मधर्मोष्टः सामबृंहितः ग्रहर्क्षदशनो वाणिजिह्वो वासवनासिकः भ्रूमध्यः संस्थितकरो ब्रह्मविद्यामदोदकः कुलाचलांसः सोमार्कघण्टो रुद्रशिरोधरः नदीनदभुजः सर्पाङ्गुलिकस्तारकानकः व्योमनाभिः श्रीदयो मेरुपृष्ठोर्णवोदरः कुक्षिस्त यक्षगन्धर्वरक्षः किन्नरमानुषः पृथ्वीकटिः सृष्टिलिङ्गः शैलो रुद्रष्टजानुकः पातालजङ्गो मुनिपात्कालाङ्गुष्ठत्रयीतनुः ज्योतिर्मण्डललाङ्गूलो हृदयालननिश्चलः हृत्पद्मकर्णिकाशाली वियत्केलिसरोवरः सद्भक्तध्याननिगडः पूजावारिनिवारितः प्रतापी काश्यापो मन्तागणको विष्टपीबली यशस्वी धार्मिको जेतप्रथमः प्रमथेश्वरः चिन्तामणिर्द्वीपपति कल्पद्रुमवनलायः रत्नमण्डापमध्यस्थो रत्नसिंहासनाश्रयः तीव्रशिरोद्रतपदोज्ज्वाली नीमोलिलालितः नन्दानन्दितपीठश्रीर्भोगदो भूषितसनः सकामदायिनी पीठः स्फुरदुग्रासनाश्रयः तेजोवति शिरोरत्नं सत्यानित्यवतंसितः सविघ्ननाशिनी पीठः सर्वशक्त्यम्बुजालयः लिपिपद्मासनाधारो वह्निधामत्रयालयः उन्नतप्रपदो गूढगुल्पः संवृतपार्ष्णिकः पीनजङ्गः श्लिष्टजानुः स्थूलोरुप्रोन्नमत्कटिः निम्ननाभिः स्थूलकुक्षिः पीनवक्षः बृहद्भुजः पीनस्कन्धः कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः भग्नवामरदस्तुङ्गः सव्यदन्तो महाहनुः रस्वनेत्रत्रयः शूर्पकर्णो निबिडमस्तकः स्तबकाकरा कुम्भाग्रो रत्नमौलिर्निरङ्कुशः सर्पहाराकटिसूत्रः सर्पयज्ञोपवीतवान् सर्पकोटीरकटकः सर्पग्रैवेयकाङ्गदः सर्पकक्षोदराबन्धः सर्पराजोत्तरच्छदः रक्तो रक्ताम्बरधरो रक्तमालविभूषणः रक्तेक्षणो रक्तकरो रक्तताल्वोष्टपल्लवः श्वेतः श्वेताम्बरधरः श्वेतमालविभूषणः श्वेतातपत्ररुचिरः श्वेतचामरविजितः सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः सर्वाभरणशोभाढ्यः सर्वशोभासमन्वितः सर्वमङ्गलमाङ्गल्यः सर्वकारणकारणं सर्वदेववरः शार्ङ्गी बीजपूरी गदाधरः शुभाङ्गलोकसारङ्गा सुतन्तुस्तन्तुवर्धनः किरीटिकुण्डलीहारी वनमाली शुभाङ्गदः इक्षुचापधरः शूलिचक्रपाणिः सरोजभृत् पाशीधृतोत्पलः शालिमञ्जरीभृत्स्वदन्तभृत् कल्पवल्लीधरो विश्वाभयदैककरो वशी अक्षमालाधरो ज्ञानमुद्रवान् मुद्गरायुधः पूर्णपात्रीकम्बुधरो विधृताङ्कुशमूलकः करस्ताम्रफलश्च्यूतकलिकाभृत्कुरटारवान् पुष्करस्थस्वर्णघटिपूर्णरत्नभिर्वर्षकः भारती नाथो विनायकरतिप्रियः महालक्ष्मीप्रियतमः सिद्धलक्ष्मीमनोरमः रमरामेशपूर्वङ्गो दक्षिणो महेश्वरः महीवराह वामङ्गो रतिकन्दर्पपश्चिमः
आमोदमोदजननः सप्रमोदप्रमोदनः संवर्धितमहावृद्धिरुद्धिसिद्धिप्रवर्धनः दन्तसौमुख्यसुमुखः कान्तिकन्दलिताश्रयः मदनवत्याश्रिताङ्घ्रि कृतवैमुख्यदुर्मुखः विघ्नसम्पल्लवः पद्मा सर्वोन्नतमदद्रवः विघ्नकृन्निम्नचरणो द्राविणी शक्तिसत्कृतः तीव्रप्रसन्नानयनो ज्वालिनी पालितैकदृक् मोहिनी मोहनो भोगदायिनी कान्तिमण्डनः कामिनी कान्तवक्त्र श्रीरधिष्ठितवसुन्दरः वसुधरामादोन्नाथो महाशङ्खनिधिप्रियः नमद्वसुमतिमाली महापद्मनिधिः प्रभुः सर्वसद्गुरुसंसेव्या शोचिष्केशहृदाश्रयः ईशानमूर्धा देवेन्द्रशिखः पवननन्दनः प्रत्युग्रनयनो दिव्यो दिव्यास्त्रशतपर्वदृक् ऐरावतादिसर्वा शावराणो वारणप्रियः वज्राद्यस्त्रपरिवारो गणचण्डसमाश्रयः जया जयपरिकरो विजया विजयावहः अजयार्चितपादाब्जो नित्यानन्दवनस्थितः विलासिनी कृतोल्लासः शौण्डी सौन्दर्यमण्डितः अनन्तनन्तसुखदः सुमङ्गलसुमङ्गलः ज्ञानाश्रयः क्रियाधार इच्छाशक्तिनिषेवितः सुभगा संश्रितपदो ललिताश्रयः कामिनीपालनः कामकामिनीकेलिलालितः सरस्वत्याश्रयो गौरीनन्दनः श्रीनिकेतनः गुरुगुप्तपदो वाचसिद्धो वागीश्वरीपतिः नलिनीकामुको वामरामो ज्येष्ठा मनोरमः रौद्रीमुद्रितपादाब्जो हुम्बीजस्तुङ्गशक्तिकः विश्वादिजननतराणः स्वाहशक्तिः सकीलकः अमृताब्धिकृतावासो मदगूर्णितलोचनः उच्छिष्टोच्छिष्टगणको गणेशगणनायकः सार्वकालिका संसिद्धिर्नित्यसेव्यो दिगम्बरः अनपायोऽनन्तदृष्टिरा प्रमेयो जरामरा अनाविलो प्रतिहतिरच्युतो मृतमक्षरः अप्रतर्क्योक्षयो जयो नादारो नमयो मलः अमेयसिद्धिरदैतमा घोरोऽग्निसमाननः अनाकारोऽब्धिभूम्यग्निबलग्नो व्यक्तलक्षणः आधारपीठमधार आधारध्येयवर्जितः आकुकेतना आशपूरक आकुमहारथः इक्षुसागरमध्यस्थ इक्षुभक्षणलालसः इक्षुचापातिरेकश्रीरिक्षुचापनिषेवितः इन्द्रगोपसमानश्रीरीन्द्रनीरसमद्युतिः इन्दीवरदलश्याम इन्दुमण्डलमण्डितः इद्मप्रिय इडाभाग इडावानिमधिरप्रियः इक्ष्वाकुविघ्नविध्वंसी इति कर्तव्यतेप्सितः ईशानमौलिरीशान ईशानप्रियहीतिहः ईशानत्रयकल्पान्ता इह मात्रविवर्जितः उपेन्द्र उडुबृन्मौलिरुडुनाथकरप्रियः उन्नतानाना उत्तुंग उदारस्त्रिदशाग्रणिः हूर्ध्वस्वानूष्मलमदाहुः ऋग्यजुःसामनयन रुद्धिसिद्धिसमर्पकः ऋजुचित्तैकसुलभो ऋणत्रयविमोचनः लुप्तविघ्नः स्वभक्तानां लुप्तशक्तिसुरद्विषां लुप्तश्रीर्विमुखार्चानां लूतविस्फोटनाशनः एकारपीठमध्यस्थ एकपादकृतासनः एजिता किल दैत्य श्रीरेदित किल संश्रयः ऐश्वर्यनिधिरैश्वर्यमैहिकामुष्मिकप्रदः ऐरम्मदसमुन्मेष ऐरावतसमाननः ओंकारवाच्य ओंकार ओजस्वानौषधीपतिः औदार्यनिधिरौदत्य धैर्य औन्नत्यनिशमः अंकुशः सुरनागनामं कुशाकारसंस्थितः अह समस्तविसर्गानं तपदेषु परिकीर्तितः कमण्डलुदरः कल्पः कपर्दी कलबाननः कर्मसाक्षी कर्मकर्ता कर्मफलप्रदः
कदम्बगोलाकाकारः कूष्माण्डगणनायकः कारुण्यदेहः कपिलः कतकः कटिसूत्रभृत् कर्वः खड्गप्रियः खड्गः कान्तान्तस्तकनिर्मलः कल्वाटशृङ्गनिलयः कट्वाङ्गी कदुरासदः गुणाढ्यो गहनो गद्यो गद्यपद्यसुधार्णवः गद्यगानप्रियो गर्जो गीतार्वणपूर्वजः गुह्यचाररतो गुह्यो गुह्यगमनिरूपितः गुहाशयो गुडाब्धिस्थो गुरुगम्यो गुरुर्गुरुः घण्टागर्गरिकामाली घटकुम्भो घटोदरः न्याकारवाच्यो न्याकारो न्याकारकारशुण्डभृत् चण्डश्चण्डेश्वरचण्डी चण्डेशश्चण्डविक्रमः चराचरपितचिन्तामणिश्चर्वणालालसः छन्दश्चन्दोद्भवश्चन्दो दुर्लक्ष्यश्चन्दविग्रहः जगद्यो निर्जगत्साक्षी जगदीशो जगन्मयः जप्यो जपपरो जाप्यो जिह्वसिंहासनप्रभुः स्रवद्गण्डोल्लसद्दानझंकारि भ्रमराकुलः टङ्कारस्पारसम्भ्रावष्टाङ्करमणिनूपुरः तद्वही पल्लवान्तस्तसर्वमन्त्रेषु सिद्धिदः डिण्डिमुण्डो डाकिनीशो डामरो डिण्डिमप्रियः डक्कनिनादमुदितो ढौङ्कोडुण्डिविनायकः तत्त्वानां प्रकृतिस्तत्त्वं तत्त्वं पदनिरूपितः तारकान्तरसंस्थानस्तारकस्तारकान्तकः स्थाणुः स्तातस्तावरं जङ्गमं जगत् दक्षयज्ञप्रमथनो धातधानं दमोदयः दयावान् दिव्यविभवो दण्डभृद्दण्डनायकः दन्तप्रभिन्नाभ्रमलो दैत्यवारणधारणः दंष्ट्रालग्नद्विपघटो देवार्तनृगजाकृतिः धनं धनं पतेर्बन्धुर्धनदो धरणीधरः ध्यानैकप्रकटो ध्येयो ध्यानं ध्यानपरायणः ध्वनिप्रकृतिचीत्कारो ब्रह्माण्डवलिमेकलः नन्द्यो नन्दिप्रियो नादो नादमध्यप्रतिष्ठितः निष्कलो निर्मलो नित्यो नित्यानित्यो निरामयः परं व्योम परं धाम परमात्म परं पदं परात्परः पशुपतिः पशुपाशविमोचनः पूर्णानन्दः परानन्दः पुराणपुरुषोत्तमः पद्मप्रसन्नवदनः प्रणताग्ननाशनः प्रमाणप्रत्ययातीतः प्रणतार्तिनिवारणः पणि अस्तः पणिपतिः पूत्कारः पणितप्रियः बाणार्चिताङ्घ्रियुगलो बालकेलिकुतूहलिः ब्रह्मार्चितपदो ब्रह्मचारी बृहस्पतिः बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः बृहन्नादाग्र्यचीत्कारो ब्रह्माण्डवलिमेकलः भ्रूक्षेपदत्तलक्ष्मिको भर्गो भद्रो भयापहः भगवान् भक्तिसुलभो भूतिदो भूतिभूषणः भव्यभूतलयो भोगदात भ्रूमध्यगोचरः मन्त्रो मन्त्रपतिर्मन्त्री मदमत्तो मनोमयः मेकलहीश्वरो मन्दगतिर्मन्दनिवेक्षणः महाबलो महावीर्यो महाप्राणो महामनः यज्ञो यज्ञपतिर्यज्ञगोप्ता यज्ञफलप्रदः यशस्करो योगगम्यो याज्ञिको याजकप्रियः रसो रसप्रियो रस्यो रञ्जको रावणार्चितः राज्यरक्षाकरो रत्नगर्भो राज्यसुखप्रदः लक्षो लक्षपतिर्लक्ष्यो लयस्थो लड्डुकप्रियः लासप्रियो लास्यपरो लाभकृल्लोकविश्रुतः वरेण्यो वह्निवदनो वन्द्यो वेदान्तगोचरः विकर्ता विश्वतश्चक्षुर्विधाता विश्वतोमुखः वामदेवो विश्वनेता वज्रीवज्रनिवारणः विवस्वद्बन्धनो विश्वधारो विश्वेश्वरो विभुः शब्दब्रह्मा शमप्राप्य शम्भुशक्तिगणेश्वरः शास्त्रशिखघ्रानिलयः शरण्याशम्बरेश्वरः षड्ऋतुकुसुमास्रग्वी षडाधारः षडक्षरः संसारवैद्यः सर्वज्ञः सर्वभेषजभेषजम् सृष्टिस्थितिलयक्रीडः सुरकुञ्जरभेदकः
सिन्दूरितमहाकुम्भः सदसद्भक्तिदायकः साक्षिसमुद्रमतनः स्वयं वेद्यः स्वदक्षिणः स्वतन्त्रः सत्यसङ्कल्पः सामगानरतः सुखी हंसो अस्ति पिशाचीशो अवनं हव्यकव्यभुक् हव्यम् उत प्रियो वृष्टो हृल्लेखमन्त्रमध्यगः क्षेत्राधिपः क्षमा भर्ता क्षमा क्षमपरायणः क्षिप्रक्षेमकरः क्षेमानन्दः क्षोणिसुरद्रुमः धर्मप्रदोऽर्थदः कामदाता सौभाग्यवर्धनः विद्याप्रदो विभवदो भुक्तिमुक्तिफलप्रदः हाभिरूप्यकरो वीरश्रीपदो विजयप्रदः सर्ववश्यकरो गर्भदोषः पुत्रपौत्रदः मेधादकीर्तिदः शोकहारि दौर्भाग्यनाशनः प्रतिवादिमुखस्तम्भो रुष्टचित्तप्रसादनः पराभिचारशमनो दुःखः बन्धमोक्षदः लवस्तृटिकलाकाष्ठा निमेषस्तत्परक्षणः घटीमुहूर्तः प्रहरो दिवा नक्तमर्निशम् पक्षो मासर्त्वयनाब्धयुगं कल्पो महालयः राशिस्तारतिथिर्योगो वारः करणमंशकं लग्नम् ओरकालचक्रं मेरुः सप्तर्षयो ध्रुवः राहुर्मन्दः कविर्जीवो बुधो भौमः शशिरविः कालः सृष्टिः स्थितिर्विश्वं स्थावरं जङ्गमं जगत् भूरापोऽग्निर्मरुद्व्यो माहं कृतिः प्रकृतिः पुमान् ब्रह्म विष्णुः शिवो रुद्र ईशः शक्ति सदाशिवः त्रिदशः पितरः सिद्ध यक्ष रक्षांसि किन्नरः सिद्ध विद्याधर भूतमनुष्यः पशवः खगः समुद्रः सरितः शैलभूतं भव्यं भवोद्भवः साङ्ख्यं पातं जलं योगं पुराणानि श्रुतिः स्मृतिः वेदाङ्गानि सदाचारो मीमांसा-न्यायविस्तरः आयुर्वेदो धनुर्वेदो गान्धर्वं काव्यनाटकं वैखानसं भागवतं मानुषं पाञ्चरात्रकं शैवं पाशुपतं कालमुखं भैरवशासनं शाक्तं वैनायकं सौरं जैनमार्हतसंहिता सदसद्व्यक्तमव्यक्तं सचेतनामचेतनं बन्धो मोक्षः सुखं भोगो योगः सत्यमनुर्महान् स्वस्ति फट् स्वधा स्वाहा श्रौषट् वौषट् वषट् नमः ज्ञानविज्ञानमानन्दो बोधः संवित्समो समः एक एकाक्षराधार एकाक्षरपरायणः एकाग्रधिरेकवीर एकोनेकस्वरूपदृक् द्विरूपद्विभुजोद्वक्षो द्विरदो द्वीपरक्षकः द्वैमातुरो द्विवदनो द्वन्द्वहीनो द्वयातिगः त्रिधाम त्रिकरस्त्रेता त्रिवर्गफलदायकः त्रिगुणात्मत्रिलोकादिस्त्रीशक्तिशस्त्रिलोचनः चतुर्विधो वृत्तिपरिवृत्तिप्रवर्तकः चतुर्बाहुश्चतुर्द्रंश्चतुरात्मचतुर्भुजः चतुर्विधोपायमहश्चतुर्वर्णाश्रमाश्रयः चतुर्थी पूजनप्रीतश्चतुर्थी तिथिसम्भवः पञ्चाक्षरात्मा पञ्चात्मा पञ्चास्यः पञ्चकृत्तमः पञ्चाधारः पञ्चवर्णः पञ्चाक्षरपरायणः पञ्चतालः पञ्चकरः पञ्चप्रणवमातृकः पञ्चब्रह्ममयस्फूर्तिः पञ्चावरणवारितः पञ्चभक्षप्रियः पञ्चबाणः पञ्चाशिकात्मकः षट्कोणपीठः षट्चक्रधाम षड्ग्रन्थिभेदकः षडङ्गध्वान्तविध्वंसी षडङ्गुलमहारथः षण्मुखः षण्मुखभ्राता षट्चक्रिपरिवारितः षड्वैरिवर्गविध्वंसी षडूर्मिभयभञ्जनः षट्तर्कधूरः षट्कर्म षड्गुणः षड्रसाश्रयः सप्तपातलचरणः सप्तद्वीपोरुमण्डलः सप्तस्वर्लोकमुकुटः सप्तसप्तिवरप्रदः सप्ताङ्गराजसुखदः सप्तर्षिगणवन्दितः सप्तछन्दोनिधिः सप्तहोत्रः सप्तस्वराश्रयः सप्ताब्दिकेलिकासरः सप्तमातृनिषेवितः
सप्तचन्दो मोदमदः सप्तचन्दो मखप्रभुः अष्टमूर्तिर्ध्येयमूर्तिरष्टप्रकृतिकारणम् अष्टाङ्गयोगफलभृदष्टपत्राम्बुजासनः अष्टशक्तिसमानः श्रीरश्वैश्वर्यप्रवर्धनः अष्टपीठोपपीठः श्रीरष्टमातृसमावृतः अष्टभैरवसेव्योऽष्टवसुवन्द्योऽष्टमूर्तिभृत् अष्टचक्रस्फुरन्मूर्तिरष्टद्रव्य अविप्रियः अष्टश्रीरष्टसामा श्रीरश्वैश्वर्यप्रदायकः नवनागासनध्यासी नवनित्यनुशासितः नवद्वारपुरावृत्तो नवद्वारनिकेतनः नवनाथमहानाथो नवनागविभूषितः नवनारायणस्तुल्यो नवदुर्गनिषेवितः नवरत्नविचित्राङ्गो नवशक्तिशिरोधृतः दशात्मको दशभुजो दशदिक्पतिवन्दितः दशाध्यायो दशप्राणो दशेन्द्रियनियामकः दशाक्षरा महामन्त्रो दशाशाव्यापि विग्रहः एकादशमहारुद्रैस्तुतश्चैकादशाक्षरः द्वादशाद्विदशाष्टाधिधूर्दण्डास्त्रनिकेतनः त्रयोदशाभिधा विश्वे देवादिदैवतम् चतुर्दशेन्द्रवरजश्चतुर्दशमनप्रभुः चतुर्दशाद्याविद्याढ्यः चतुर्दशजगत्पतिः सामपञ्चदशः पञ्चदशिशीतांशुनिर्मलः तिथिपञ्चदशाकारस्थित्या पञ्चदशार्चितः षोडशादरनिलयः षोडशश्वरमातृकः षोडशान्तापदावासः षोडशेन्दुकलात्मकः कलासप्तदशी सप्तदशाक्षरः अष्टादशद्वीपपतिरष्टादशपुराणकृत् अष्टादशौषधी सृष्टिरष्टादशविधिः स्मृतः अष्टादशलिपि व्यष्टिसमष्टिज्ञानकोविदः अष्टादशान्नसम्पत्तिरष्टादशविजातिकृत् एकविंशः पुमानेकविंशत्यङ्गुलिपल्लवा चतुर्विंशतितत्त्वात्मा पञ्चविंशाख्यपूरुषः सप्तविंशतितारेशः सप्तविंशतियोगकृत् द्वात्रिंशद्वैराग्वाधीशश्चतुस्त्रिंशन्महारथः षट्त्रिंशत्तत्त्वसम्भूतिरष्टत्रिंशत्कलात्मकः पञ्चाशद्विष्णुशक्तिशः पञ्चाशन्मतृकालयः द्विपञ्चाशद्वपुः श्रेणित्रिषष्ट्यक्षरसंशयः पञ्चाशदक्षरश्रेणी पञ्चाशद्रुद्रविग्रहः चतुष्षष्टिमहासिद्धियोगिनिवृन्दवन्दितः नमदेकोनपञ्चाशन्मरुद्वर्गनिरर्गलः चतुष्षष्ट्यर्थनिर्णेता चतुष्षष्टिकलानिधिः अष्टषष्टिमहातीर्थक्षेत्रभैरववन्दितः चतुर्नवतिमन्त्रात्मा षण्णवत्यधिकप्रभुः शतानन्दः शतधृतिः शतपत्रायतेक्षणः शतानीकः शतमुखः शताधारवरायुधः सहस्रपत्रनिलयः सहस्रफणिभूषणः सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपात् सहस्रनामा संस्तुत्य सहस्राक्षबलापहः दशसाहस्रपणिभृत्पणिराजकृतासनः अष्टशीतिसहस्राद्यमहर्षिस्तोत्रपाठितः लक्षदारः प्रियादारो लक्षदारमनोमयः चतुर्लक्षजपप्रीतश्चतुर्लक्षप्रकाशकः चतुरशीतिलक्षणां जीवनां देहसंस्थितः कोटिसूर्यप्रतीकाशः कोटिचन्द्रांशुनिर्मलः शिवोद्भवाद्यष्टकोटिवैनायकधुरन्धरः सप्तकोटिमहामन्त्रमन्त्रितावयवद्युतिः त्रयस्त्रिंशत्कोटिसुराश्रेणिप्रणतपादुकः अनन्तदेवतासेव्यो ह्यनन्तशुभदायकः अनन्तनामानन्त श्रीरनन्तोऽनन्तसौख्यदः अनन्तशक्तिसहितो ह्यनन्तमुनिसंस्तुतः इति वैनायकं नाम्नं सहस्रमिदमीरितम् इदं ब्राह्मणे मुहूर्ते यः पठति प्रत्यहं नरः करस्तं तस्य सकलं हैकामुष्मिकं सुखम्
आयुरारोग्यमैश्वर्यं धैर्यं शौर्यं बलं यशः मेधप्रज्ञा धृतिः कान्तिः सौभाग्यमभिरूपतः सत्यं दया क्षमा शान्तिर्दाक्षिण्यं धर्मशीलता जगत्संवननं विश्वसंवातो वेदपाटवं सभापाण्डित्यमौदार्यं गाम्भीर्यं ब्रह्मवर्चसम् ओजस्तेजः कुलं शीलं प्रतापो वीर्यमार्यतः ज्ञानं विज्ञानमास्तिक्यं स्थैर्यं विश्वासता तथा धनधान्यादिवृद्धिश्च सकृदस्य जपाद् भवेत् वश्यं चतुर्विधं विश्वं जपादस्य प्रजायते राज्ञो राजकलत्रस्य राजपुत्रस्य मन्त्रिणः जपते यस्य वश्यार्थे स दासस्त्यस्य जायते धर्मार्थकाममोक्षाणाम् अनायासेन साधनं शाकिनी डाकिनी रक्षया क्षग्रहभयापहम् साम्राज्यसुखदं सर्वसपत्नां मदमर्दनं समस्तकलहध्वंसी दग्धबीजप्ररोहणं दुःस्वप्नशमनं क्रुद्धस्वामिचित्तप्रसादनं षड्वर्गष्टमहासिद्धित्रिकालज्ञानकारणं परकृत्यप्रशमनं परचक्रप्रमर्दनं सङ्ग्राममार्गे सवेशमिदमेकं जयावहं सर्ववन्द्यत्वदोषघ्नं गर्भरकैककारणं पठ्यते प्रत्यहं यत्र स्तोत्रं गणपतेरिदं देशे तत्र न दुर्भिक्षमीतयो दुरितानि च न तद्गेहं जहाति श्रीर्यत्रयां जप्यते स्तवः क्षयकुष्ठप्रमे आर्षा भगंधरविषूचिकः गुल्मं प्लीहनमाशमानमतिसारं महोदरं कासं श्वासमुदावर्तं शूलं शोफमयोदरं शिरोरोगं वमिक्कां गण्डामालमरोचकम् वातापित्तकफद्वन्द्वा त्रिदोषजनितज्वरम् आगन्तु विषमं शीतमुष्णं चैकादिकम् इत्याद्युक्तमनुक्तं वा रोगदोषादिसम्भवं सर्वं प्रशमयात्याशु स्तोत्रस्यास्य सकृज्जपः प्राप्य तेऽस्य जपत्सिद्धि स्त्रीशूद्रैपतितैरपि सहस्रनाममन्त्रोऽयं जपितव्यशुभाप्तये महागणपते स्तोत्रं सकामप्रजपन्निदम् इच्छया सकलान् भोगानुपभुज्येय पार्थिवान् मनोरथफलैर्दिवैर्यो मया नैर्मनोरमै चन्द्रेन्द्रभास्करोपेन्द्र ब्रह्मशर्वादिसद्मसु कामरूपः कामगतिः कामदः कामदेश्वरः भुक्त्वा एतेप्सितान् भोगान् भीष्मैः सह बन्धुभिः गणेशानुचरो भूत्वा गणो गणपतिप्रियः नन्दीश्वरादिसानन्दैर्नन्दितः सकलैर्गणैः शिवभ्यां कृपया पुत्रनिर्विशेषं च लालितः शिवभक्तः पूर्णकामो गणेश्वरवरात् पुनः जातिस्मरो धर्मपरः सार्वभौमो विजायते निष्कामस्तु जपनित्यं भक्त्या विघ्नेशतत्परः योगसिद्धिं परां प्राप्य ज्ञानवैराग्यसंयुतः निरन्तरे निराबाधे परमानन्दसमुन्नीते विश्वोत्तीर्णे परे पूर्णे पुनरावृत्तिवर्जिते लीनो वैनायके धाम्नि रमते नित्यनिवृते यो नामाभिर्भूतैर्दत्तैः पूजयेदर्चयेन् नरा राजानो वश्यतां यान्ति रिपवो यान्ति दासतां तस्य सिद्ध्यन्ति मन्त्राणां दुर्लभश्चेष्टसिद्धयः मूलमन्त्रादपि स्तोत्रमिदं प्रियतमं मम नभस्ये मासि शुक्लायां चतुर्यां मम जन्मनि दूर्वाभिर्नामभिः पूजां तर्पणं विधिवच्चरेत् अष्टद्रव्यैर्विशेषेण कुर्याद्भक्तिसुसंयुतः तस्यैप्सितं धनं धान्यम् ऐश्वर्यं विजयो यशः भविष्यति न सन्देहः पुत्रपौत्रादिकं सुखम् इदं प्रजपितं स्तोत्रं पठितं श्रावितं श्रुतं व्याकृतं चर्चितं ध्यातं विमृष्टमभिवन्दितं ह्यामुत्र च विश्वेशं विश्वैश्वर्यप्रदायकं स्वच्छान्दचारिणाप्येषा येन सन्धार्यते स्तवः स रक्षते शिवोद्भूतैर्गणैरद्यष्टकोटिभिः लिखितं पुस्तकस्तोत्रं मन्त्रभूतं प्रपूजयेत् तत्र सर्वोत्तमा लक्ष्मी सन्निधत्ते निरन्तरं दानैरशेषैरखिलैर्वतैश्च तीर्थैरशेषैरखिलैर्मखैश्च
न तत्फलं विन्दति यद्गणेशसहस्रनामस्मरणेन सद्यः। एतन्नाम्नां सहस्रं पठति दिनमणौ पुत्र अम्रोजिहाने सायं मध्यं दिने वा त्रिश्रवणमथवा सन्ततं वा जनो यः स स्याद्यैश्वर्यद्युर्यः प्रभवति वचसां कीर्तिमुच्चैस्तनोति हि दारिद्र्यं हन्ति विश्वं वशयति सुचिरं वर्धते पुत्रपौत्रैः। अकिञ्चनोऽप्येकचितो नियतो नियतासनः प्रजपंश्चतुरो मासान् गणेशार्चनतत्परः दरिद्रतां समुन्मूल्य सप्तजन्मानुगामपि लभते महतीं लक्ष्मीमीत्याज्ञपारमेश्वरिः। आयुष्यं वीतरोगं कुलमतिविमलं सम्पदाश्चर्तिनाशः कीर्तिनित्यावदात भवति खलु नवकान्तिरव्याजभव्या पुत्राः सन्तः कलत्रं गुणवदभिमतं यद्यदन्यच्च तत्तनित्यं यः स्तोत्रमेतत् पठति गणपतेस्तस्य अस्ते समस्तम् गणं जयो गणपतिर्हेरम्बो धरणीधरः महागणपतिर्बुद्धिप्रियः क्षिप्रप्रसादनः अमोघसिद्धिरमृतमन्त्रश्चिन्तामणिर्निधिः सुमङ्गलो बीजमाशपूरको वरदः कलः काश्यपो नन्दनो वाचसिद्धो ढुण्डिर्विनायकः मोदकैरेभिरत्रैकाविंशत्यनामभिः पुमान् उपायनं ददेद्भक्त्या मत्प्रसादं चिकीर्षति वत्सरं विघ्नराजो स्यात् तथ्यमिष्टार्थसिद्धये यः स्तौति मद्गतमना ममाराधनतत्परः स्तुतो नाम्ना सहस्रेण तेनाहं नात्र संशयः नमो नमः सुरवरपूजिताङ्ग्रहे नमो नमो निरुपममङ्गलात्मने नमो नमो विपुलदैकसिद्धये नमो नमः करिकलभाननायते किङ्किणीगणरचितचरणा प्रकटितगुरुमितचारुकरणा मदजललहरीकलितकपोलः शमयतु दुरितं गणपतिनाम्ना इति श्रीगणेशपुराणे उपासनाखण्डे ईश्वरगणेशसंवादे गणेशसहस्रनामस्तोत्रं नाम षट्चत्वारिंशोऽध्यायः।